ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ पञ्चदशोऽध्यायः। राजोवाच बलेः पदत्रयं भूमेः कस्माद्धरिरजाचत भूत्वेश्वरः कृपणवत् लब्धार्तोऽपि बबन्धतम् एतद्वेदितुम् इच्छामो महत्कौतूहलं हि नः यज्ञेश्वरस्य पूर्णस्य बन्धनं चाप्यनागसः। श्रीशुक उवाच पराजितश्रीरसुभिश्च हापितो हीन्द्रेण राजन् भृगुभिः स जीवितः सर्वात्मना तान् भजद् भृगून् बलिः शिष्यो महात्मार्तनिवेदनेन तं ब्राह्मणा भृगवः प्रीयमाणा अयाजयन् विश्वजिता त्रिनाकं जिगीषमानं विधिनाभिषिच्य महाभिषेकेन महानुभावाः ततो रतः काञ्चनपट्टनद्धो अयाश्च हर्यश्वतुरङ्गवर्णाः त्वजश्च सिंहेन विराजमानो हुताशनादासः वीर्भिरिष्टात् धनुश्च दिव्यं पुरटोपनद्धं तूणावरिक्तो कवचं च दिव्यं पितामहस्तस्य दधौ च मालाम् अम्लानपुष्पां जलजं च शुक्रः एवं स विप्रार्जितयोधनार्तस्तैः कल्पितस्वस्य यनोत विप्रान् प्रदक्षिणीकृत्य कृतप्रणामः प्रह्रादमामन्त्र्य नमश्चकार अतारुह्य रथं दिव्यं भृगुदत्तं मगारतः सुस्रग्धरोत् सन्नह्य धन्वी खड्गी धृतेषु धिः हेमाङ्गदलसद्बाहुः स्फुरन्मकरकुण्डलः रराजरथमारूढो धिष्ण्यस्त इव हव्यवाट् तुल्यैश्वर्यबलश्रीभिः स्वयूतैर्दैत्ययूतपैः पिबद्भिरिवकं दृग्भिः दहद्भिर्परिधीनिव वृतो विकर्षन् महतीमासुरीं ध्वजिनीं विभुः ययावीन्द्रपुरीं स्वृद्धां कम्पयन् इव रोधसी रम्याम् उपवनोद्यानैः श्रीमद्भिर्नन्दनादिभिः कूजद्विहङ्गमिदुनैः गायन्मत्तमधुव्रतैः प्रवालफलपुष्पोः उभारशाकामरद्रुमैः हंससारसचक्राह्व कारण्डवकुलाकुलाः नलिन्यो यत्र क्रीडन्ति प्रमदासुरसेविताः आकाशगङ्गया देव्या वृतां परिकभूतया प्राकारेणाग्निवर्णेन साटालेनोन्नतेन च रुक्मपट्टकपाटैश्च द्वारैर्स्फटिकगोपुरैः जुष्टां विभक्तप्रपथां विश्वकर्म विनिर्मितां सभाचत्वररथ्याढ्यां विमानैरन्यैर्बुधैर्युतां शृङ्गाटकैर्मणिमयैः वज्रविद्रुमवेदिभिः यत्र नित्यवयोरूपाः श्यामा विरजवाससः भ्राजन्ते रूपवन्नार्यो ह्यर्चेर्भिरिव वह्नयः सुरस्त्रीकेशविभ्रष्ट नवसौगन्धिकस्रजां यत्रामोदमुपाधाय मार्गावाति मारुतः हेमजालाक्ष निर्गच्छद् धूमेना गुरुगन्धिना पाण्डुरेण प्रतिच्छन्न मार्गे यान्ति सुरप्रियाः
मुक्तावितानैर्मणिहेमकेतुभिः नानापताकावलभिभिरावृतां शिखण्डिपारावतभृङ्गनादितां वैमानिकस्त्रीकलगीतमङ्गलां मृदङ्गशङ्कानकदुन्दुभिस्वनैः सतालवीणामुरजर्ष्टिवेणुभिः नृत्यैर्सवाद्यैर्वुपदेवगीतकैः मनोरमां स्वप्रभयाजितप्रभां यां न व्रजन्त्यधर्मिष्ठाः कलाभूतद्रुहशटाः मानिनः कामिनो लुब्धा येभिर्हीना व्रजन्ति यत् तां देवदानीं सवरूतिनीपतिः बहिः समन्तादुरुरुधे प्रतन्यया आचार्यदत्तं जलजं महास्वनं दद्मौ प्रयुञ्जन् भयमिन्द्रयोषितां मघवांस्तमभिप्रेत्य बलिः परमं उद्यमं सर्वदेवगणोपेतो गुरुमेतदुवाचः भगवन्वुद्यमो भूयान् बलेर्नः पूर्ववैरिणः अविषह्यमिमं मन्ये केनासीत् तेजसोर्जितः नैनं कश्चित् कुतो वापि प्रतिव्योढुमधीश्वरः पिबन् इव मुखेनेधं लिहन् इव दिशो दश दहन्निव दिशो दृग्भिः संवर्ताग्निरिवोतितः ब्रूहि कारणम् एतस्य दुर्दर्शत्वस्य मद्रिपोः ओजस्सहो बलं तेजो यत एतत् समुद्यमः गुरुरुवाच जानामि मघवन् शत्रोः उन्नतेरस्य कारणम् शिष्यायोपभृतं तेजो भृगुभिर्ब्रह्मवादिभिः भवद्विदो भवान् वापि वर्जयित्वेश्वरं हरिं नास्य शक्तः पुरस्तातुं कृतान्तस्य यथा जनाः तस्मान्निलयमुत्सृज्य यूयं सर्वे त्रिविष्टपं यातकालं प्रतीक्षन्तो यतः शत्रोर्विपर्ययः एष विप्रबलोदर्घः सम्प्रत्यूर्जितविक्रमः तेषां एवापमान्येन सानुबन्धो विनक्ष्यति एवं सुमन्त्रितार्तास्ते गुरुणार्तानुदर्शिना हित्वा त्रिविष्टपं जग्मुः गीर्वाणाः कामरूपिणः देवेष्वतनिलीनेषु बलिर्वैरोचनः पुरीं देवधानीमधिष्ठाय वशं निन्ये जहत्रयं तं विश्वजयिनं शिष्यं भृगवः शिष्यवत्सलाः शतेन हयमेधानाम् अनुव्रतमया जयन् ततस्तदनुभावेन भुवनत्रयविश्रुतां कीर्तिं दिक्षु वितन्वानः सरेज उडुराडिव बुभुजे च श्रियं स्मृद्धां द्विजदेवोपलम्बितां कृतकृत्यमिवात्मानं मन्यमानो महामनाः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे पञ्चदशोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणम् अष्टमस्कन्धः अथ अष्टादशोऽध्यायः। श्रीशुक उवाच इत्थं विरिञ्च स्तुतकर्मवीर्यः प्रादुर्बभूवामृतभूरधित्यां चतुर्भुजः शङ्खगदाब्जचक्रः
पिशङ्गवासा नलिनायते क्षणः श्यामावदातो जशराजकुण्डलत्विषोल्लसत् श्रीवदनाम्बुजः पुमान् श्रीवत्सवक्षावलयाङ्गदोल्लसत् क्रीटकाञ्चीगुणचारुणो पुरः मधुव्रतव्रातविगुष्टया स्वया विराजितश्रीवनमालया हरिः प्रजापतेर्वेश्मतमस्वरोच्चिषा विनाशयन् कण्ठनिविष्टकौस्तुभः दिशः प्रसीदुः सलिलाशयास्तदा प्रजाः प्रहृष्टा ऋतवो गुणान्विताः द्यौरन्तरिक्षं क्षितिरग्निजिह्वा गावो द्विजासन् जगृशोर्नघाश्च श्रोणायां श्रवणद्वादश्यां मुहूर्ते अभिजिति प्रभुः सर्वे नक्षत्रताराध्याः चक्रुस्तज्जन्मदक्षिणम् द्वादश्यां सविता तिष्ठन् मध्यन्धिनगतो नृप विजया नाम सा प्रोक्ता यस्यां जन्म विदुर्हरेः शङ्खदुन्दुभयो नेदुः मृदङ्गपणवाणकाः चित्रवादित्रतूर्याणां निर्घोषस्तु मुलो भवते प्रीताश्चाप्सरसोऽनृध्यन् गन्धर्वप्रवरा जगुः तुष्टुवुर्मुनयो देवा मनवः पितरो अग्नयः सिद्धविद्याधरगणाः स किं पुरुषः किन्नराः चारणायक्षरक्षांसि सुपर्णाभुजगोत्तमाः गायन्तो अतिप्रशंसन्तो नृत्यन्तो विबुधानुगाः अतिथ्याश्रमपदं कुसुमैर्समवाकिरन् दृष्ट्वातिथिस्तं निजगर्भसम्भवं परं पुमांसं मुदमाप विस्मिता गृहीतदेहं निजयोगमायया प्रजापतिश्चाह जयेति विस्मितः यत्तद्वपुर्भाति विभूषणायुधैः अव्यक्तचिद्व्यक्तमधारयद्धरिः बभूव तेनैव स वामनो वटुः सम्पश्यतोर्दिव्यगतिर्यथा नटः तं वटुं वामनं दृष्ट्वा मोदमाना महर्षयः कर्माणि कारयामासुः पुरस्कृत्य प्रजापतिं तस्योपनीयमानस्य सावित्रीं सविता ब्रवीत् बृहस्पतिर्ब्रह्मसूत्रं मेखलां कश्यपो दधात् ददौ कृष्णाजिनं भूमिः दण्डं सोमो वनस्पतिः कौभीनाच्छादनं माता द्यौश्छत्रं जगतः पतेः कमण्डलं वेदगर्भः कुशांस्तप्तर्षयो ददुः अक्षमालां महाराजा सरस्वत्यव्ययात्मनः तस्मायित्युपनीताय यक्षराट् पात्रिकामदात् भिक्षां भगवती साक्षात् उमातादम्बिका सती स ब्रह्मवर्चसेनैवं सभां सम्भावितो वटुः ब्रह्मर्षिगणसञ्जुष्टाम् अत्यरोचतमारिषः समिद्धमाहितं वह्निं कृत्वा परिसमोहनं परिस्तीर्य समभ्यर्च्य समिद्भिरजुहोद्द्विजः श्रुत्वाश्वमेधैर्यजमानमूर्जितं बलिं भृगूनामुपकल्पितैस्ततः जगाम तत्राखिल सारसंवृतो भारेण गां सन्नमयन् पदे पदे तं नर्मदायास्तट उत्तरे भलेः यऋद्विजस्ते भृगुकच्च सम्यके प्रवर्तयन्तो भृगवः क्रतूतमं व्यचक्षताराधूदितं यथा रविं
तरिद्विजो यजमानः सदस्या हतद्विषो वामन तेजसा नृप सूर्यः किलायाद्युतवा विभावसुः सनत्कुमारो तदिदृक्षया क्रतोः इत्थं स शिष्येषु भृगुष्वनेकधा वितर्क्यमानो भगवान् स वामनः छत्रं स दण्डं स जलं कमण्डलं विवेश बिभ्रदहयमेदवाटम् मौञ्ज्यामेकलया वीतम् उपवीताजिनोत्तरं जटिलं वामनं विप्रं मायामानवकं हरिं प्रविष्टं वीक्ष्य भृगवः सशेष्यास्ते सहाग्निभिः प्रत्यगृह्णन् समुत्थाय संक्षिप्तास्तस्य तेजसा यजमानः प्रमुदितो दर्शनीयं मनोरमं रूपानुरूपावयवं तस्मासनमाहरत् स्वागतेनाभिनन्द्याध पादौ भगवतो बलिः अवनिज्यार्चयामास मुक्तसङ्घमनोरमं तत्पादशौचं जनकल्मषापहं स धर्मविन्मोज्ञादधात् सुमङ्गलं यद्देवदेवो गिरिशश्चन्द्रमौळिः दधारमूर्ध्ना परया च भक्त्या बलिरुवाच स्वागतं ते नमस्तुभ्यं ब्रह्मन् किं करवामते ब्रह्मर्षीणां तपः साक्षात् मन्ये त्वार्यवपुर्धरम् अद्य नः पितरस्तृप्ता अद्य नः पावितं कुलम् अद्य स्विष्टक्रतुरयं यद्भवानागतो गृहान् अद्याग्नयो मे सुहुता यथाविधि द्विजात्मजत्वच्चरणावने जनैः हतां हसोवार्भिरियं च भूरहो तथा पुनीता तनुभिः पतैस्तव यद्यद्वठो वाञ्छसि तत्प्रदीच मे त्वामर्तिनं विप्रसुतानुतर्कये गां काञ्चनं गुणवद्धाममृष्टं तथान्नपेयं उत वा विप्रकन्यां ग्रामान् समृद्धान् स्तुरगान् गजान् वा रतांस्तथार्हत्तमसम्प्रति च। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे बलिवामनसंवादे अष्टादशोऽध्यायः। ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।